ॐ शुक्लांभरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विदर्वक्त्रद्या पारिषाढ्या पराशदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनवतारं शक्त्यै पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिम्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मविधे वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरं शान्तनवं पुनरेवाभ्येवशत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कामचन्दः प्रापन्युर्मानवः शुभं। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः। तमेव चर्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत्। ब्राह्मण्यां सर्वधर्माग्नां लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूता भवोद्भवम्। एषे मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्यः पुण्डरीकाक्षं स्तवैराचार्यणा रसदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मः परमं यो परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानां यो व्यापितः। यथा सर्वाणि भूतानि भवत्यादियुगागमे यास्मिन् च प्रलयं यन्ति पुनरेव युगाक्षयः। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि व्याख्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसमे हृदयं तस्य सन्त्यार्थे विनियच्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता। अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दन षष्ठीति शक्तिः उद्भवक्षोभन देव इति परमो मन्त्रः। शङ्खबृन्नन्दिकी चक्रीति कीलकम् श्राङ्गदन्वा गदाधर इति अस्त्रं रातङ्गपाणि रक्षोभ्य इति नेत्रं त्रिसामसामगस्सामीति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिगबन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यार्थं सहस्रनाम जपे विनियोगः। ध्यानम् क्षीरोदान्वत् प्रदेशे शुचिमणिविलसत् सैकते मौक्तिकानां माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरथभ्रैरुपविरिचितैः मौक्तपीयूषवर्षैः आनन्दीन पुण्यधरिणि नलिनि गदाधर शङ्खपाणिर्मुकुन्दः भूपाधाव यस्य नभिरव्यदसुरनिलचन्द्रसूर्यौ च नेत्रैः कर्णावसशिरोधमुगमभिधेनो यस्य वस्तेयमब्धिः अन्धस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनमपुषं विष्णुमीशं नमामि।
ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। मेघश्यामं पीतकौसेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। शाशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसासरेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमासिंहासनोपरि आसीनामं बुधश्यामं मायातक्षामलघृतं चन्द्रनाना चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मणी सत्यभामाभ्यं सहितं कृष्णमाश्रये। ॐ विश्वस्मै नमः। विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूताकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमः गतिः अव्यायः पुरुषः साक्षी क्षेत्रज्ञोऽसार एव च योगो योगविदं नेतः प्रधानपुरुषेश्वरः नारसिंहा वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वस्तिवस्थानुर्भूतादिर्निधिरव्ययः शाम्भवो भावनो भर्ता प्राभवः प्राभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः आनन्दी निधनो धाता विधाता धतुरत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्वष्टस्थविष्ठा स्थाविरो ध्रुवः अग्राहः शाश्वतो कृष्णो लोहिताक्षो प्रतार्दनः प्रभूतस्त्रिकृतधाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणज्येष्ठश्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदना ईश्वरो विक्रमी धान्वी मेधान्वी विक्रमः क्रमः अनुत्तमो दुरादर्शो कृतघ्नः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः अह संवत्सरो व्याला प्रत्याह सर्वदर्शनः अज सर्वेश्वर सिद्धा सिद्धि सर्वदिरच्युतः वृषा कापिरमीयात्मा सर्वयोग विनिष्ठुतः वसुर्वसुमानः सत्यः सम्मात्मा सम्मितः समः अमोघः पुण्डरीकाक्ष वृषकर्मा वृषाकृतिः रुद्रो बाहुशीरबभ्रुर्विश्वः योनिश्चुतिश्रवः अमृतः शाश्वतश्चानुर्वरारोहो महत्तपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्रजिष्णुर्भोजनं भोक्तः सहिष्णुर्जगतादिजः अनाघो विजयो जेतः विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिदुक् महेश्वासो माहिभर्तः श्रीनिवासः सतं गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदम्पतिः मरीचिर्दामनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यु सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मार्शनश्चाष्ट विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषश्राग्वी वचस्पातिरुदारधिः अग्रनिर्गामनी श्रीमान् न्यायो नेतः समीरणः सहस्रमूर्ध विश्वात्मा सहस्रक्ष सहस्रपात् अवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहसंवर्तको वानिर् अनिलो धारणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जानुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषही वृषभो विष्णुर्वृषपर्वो वृषोधरः
वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसदो वसुः नैकरूपो बृहद्रूपः शिबविष्टप्रकाशन ओजस्तेजो द्युतिधारा प्रकाशात्मा प्रतापनः रुद्धस्पष्टक्षरो मन्त्रश्चन्द्रं शुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुसुरेश्वरः औषधं जागतस्तेतु सत्याधर्मा पराक्रमः भूतभव्यभवन्नाथः पावनः पावनो अनलः कामः कामकृत्कान्तः कामः कामप्रदा प्रभुः युगादिकृत् युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित् इष्टो विशिष्टशिष्टेश्च शिखण्डीनांशो वृषः क्रोधाः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रातितः प्राणः प्राणदो वासवानुज अपं निधिरधिष्ठानमप्रमत्ता प्रतिष्ठितः स्कन्धः स्कन्धधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारनस्तारः सौरः सौरिर्जनेश्वरः अनुकूलशतावर्ता पद्मी पद्मविभीक्षणः पद्मनाभो अरविन्दक्ष पद्मगर्भा शरीरभृत् महर्दिरुद्धरुद्धात्मा महक्षो गरुडध्वजः अतुलस्सरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीमान् सम्मितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्सः महीधरो महाभोगो वेगावानमितशनः उद्भवक्षोभनो देवन् श्रीगर्भ परमेश्वरः कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिर्परमस्पष्टः तुष्टस्पुष्टः शुभेक्षणः रामो विरमो विराटो मार्गो नेयो नयो नः वीरः शक्तिमतं श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदः प्राणवपृतुः हिरण्यगर्भो शत्रुघ्नो व्यप्तो वायुरधोक्षजः ऋतुसुदर्शनकालपरिमेशिटिपरिग्रह उग्रः संवत्सरो दक्षो विश्रमो विश्वदक्षिणः विस्तरस्तावरस्थानं प्रमाणं बीजमव्ययम् अर्थनार्थो महाकोशो महाभोगो महाधनः अनिर्विन्नस्तविष्टोभुर्धर्मयुपो महामकः नक्षत्रनेमिर्नक्षत्रे क्षमक्षमः समीहनः यज्ञो यज्ञो महज्ञश्च ऋतुसत्रं सतं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदा सुहृत् मनोहरो जिताक्रोधो वीरबाहुर्विधारणः स्वापनस्वावशो व्यापी नैकात्मा नैककर्मकृतः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुब्धर्मकृद्धर्मी सदक्षरमक्षरम् अविघ्नता सहस्रं शूर्विधाता कृतलक्षणः गभस्तीनेमि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्या पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमापो अमृतापसोमा पुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दशर्हा सत्त्वतं पतिः जीवो विनयितः साक्षी मुकुन्दो अमितविक्रमः अम्बोनिधिरनन्तात्मा महादादिशयोनतकः अजो महर्हस्वभाव्यो जितमित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपादस्थिदशध्यक्षो महाशृङ्गाकृतान्तकृत् महावराहु गोविन्दः शुशेनः कनकङ्गदिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदस्वङ्गो अजितकृष्णो दुदसङ्कर्षणच्युतः वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्घटिसत्तमः सुधान्वाखण्डपरशुर्धारुणो द्राविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वचस्पातिरयोनिजः त्रिसामसामगस्साम निर्वनं भीषजं भिषक् सन्न्यासकृच्चमस्सन्तो निष्ठशान्तिपरायणम् शुभाङ्गशान्तिदश्चष्ट कुमुद कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभक्षो वृषाप्रिया अनिवर्ती निवृत्तात्मा संक्षेप्तक्षेमकृच्चिवः श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमतं वरः श्रीधर श्रीकर श्रेय
श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयीश्रयः स्वक्षस्वङ्गशान्तनन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्न संशयः उदीर्णः सर्वतश्चाक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरता प्रद्युम्नो अमितविक्रणः कालनेमिः निहवीरः सौरः सौरिर्जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिया हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनन्तो धनञ्जयः ब्राह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्म विवर्धनः ब्राह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रिया महाक्रमो महाकर्मा महातेजा महोरगः महक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोत्ररणप्रियः पूर्णापुरैत पुण्य पुण्यकीर्तिरनामयः मनोजवस्तीर्थकारो वसुरेतः वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमानः हविः सद्गतिः सत्ता सद्भूति सत्परायणा सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतवासो वासुदेवो सर्वसु निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरो अत पारिजातः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिर्शतानना एको नैकसवाका किं यत् तत्पदम् अनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वरङ्गश्चन्दनङ्गदिः वीरः विषमशून्यो घृतासिरचलश्चलः अमानीमनदो मन्यो लोकस्वामी त्रिलोकधृक् सुमेधमेधजो धन्यः सत्यमेधधराधरः तेजो वृषोदितिधारः सर्वशास्त्रभूतं वरा प्राग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्भावश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपत् समवर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरवास दुरारिः शुभाङ्गो लोकसारङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरो सुन्दो रत्ननाभसुलोचना अर्को वाजस्तनशृङ्गी जयन्तः सर्वविद्यैः सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यो पावनो अनिलः अमृतशुमृत्पवुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतसिद्धः शत्रुजित् शत्रुतापनः न्यागृदो अदुम्बरस्वत्तश्चनुरन्ध्रनिशुब्धनः सहस्रर्ची सप्तजीवा सप्तैदः सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशास्तूलो गुणभृन्निर्गुणो महन् अद्रुतस्वत्रुतस्वस्य प्रग्वंशो वंशवर्धनः भराभृत्कातितो योगी योगीशः सर्वकामदः आश्रमश्रामणश्याम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितः अपराजितः सर्वसाहो नियन्तः नियमो यमः सत्त्वावान् सत्त्विकः सत्यः सत्यधर्मपरायण अभिप्रायप्रियर्होर्य प्रियकृत्प्रीतिवर्धनः विहयस्सागतिर्ज्योति सुरुचिर्हुतभुग्विभुः रविर्वीरोचनः सूर्यः सविता रविलोचनः अनन्ताहुतभुग्भोक्तः सुखदोनैकजोग्रजः अनिर्विन्नः सदामर्षि लोकाधिष्ठानमद्भुता सनत्सनातनः ताम कपिला कपिरव्ययः स्वस्तिदस्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रम्युर्जितशासनः शब्दातिगः शब्दसाः शिशिरः सर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षीमिनम्बरः विद्वत्तमो वीतभाय पुण्यश्रवणकीर्तनः उत्तरनो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः राक्षसो सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तो श्रीजितमन्युर्भयापः चतुराश्रो गभीरात्मा विदिशो व्यादिशो दिशः आनन्दिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जानजन्मन्दिर्भीमो भीमः पराक्रमः आधारनिलयो धाता पुष्पहासप्रजाग्रजः ऊर्ध्वगः सत्पटञ्चारः प्राणदः प्राणवः पनः
प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वः सवितः प्रपीतिं महा यज्ञो यज्ञपतिर्यज्ञ यज्ञङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नम् अन्नद एव च आत्मयोनि स्वयं जातो वैखनः सामगायनः देवकीनन्दन षष्ठेति क्षितीशपापनाशना शङ्खबृन्नन्दिकी चक्री शाङ्गदन्वा गदाधरा रातङ्गपाणि रक्षोभ्य सर्वप्राहरानयुधा सर्वप्राहरानयुध ॐ नम इति वानमली गडी शङ्गी शङ्की चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो अभिरक्षतु श्रीवासुदेवो रक्षोत्यों नम इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामाशिष्येन प्रकीर्तितं या इदं शृणुयात् नित्यं यश्चपि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदन्तगो ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधानः समृद्धस्य शूद्रसुखमवप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चर्तमप्नुयात् कामनावाप्नुयात् कामी प्रजार्थी चप्नुयात् प्रजम् भक्त इमान्यस्तद्दुताय स्तुतिसद्गतमानसा सहस्रं वासुदेवस्य नम्नमेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं यति प्राधान्यमेव च अचलं श्रेयमाप् प्राप्नोति श्रेय प्राप्नोतनुत्तमं नाभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगद्युतिमान् बालरूपगुणान्वितः रोगर्तो मुच्यते रोगद्बद्धो मुच्येते बन्धनात् भयान्मुच्येते भीतस्तु मुच्येतापन्न आपदा दुर्गन्यतीतरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमान्वितः वासुदेवो श्रेयोमार्तो वासुदेवो परायणः सर्वपापविशुद्धात्मा यति ब्रह्म सनातनं न वासुदेवस्य भक्तानामाशुभं विद्वते क्वचित् जन्म मृत्युजराव्याधि भयं नैवापजायते एमं स्तवमधीयान श्रद्धाभक्तिसमान्वितः युज्ये ततः सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न मत्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योषचन्द्रकनक्षत्र खं दिशो भूर्भुवो दधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः सासुरसुरगन्धर्वं सायक्षोरागरक्षसं जगद्वशे वर्ततेदं कृष्णस्य साचरच्चरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवन्महन्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वगमनमचर प्रथमं परिकल्पते आचर प्रथमो धर्मो धर्मस्य प्रभुरच्युतः ऋषयोऽपीतरो देवः महाभूतानि धातवः जङ्गमज्जङ्गमं चेदं जगन्नारायणोद्भवं योगज्ञान तथा संख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकन्वप्यभूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्करक्षं न ते यन्ति पराभवं नम इति व्यास उवाच वासनत्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुत ॐ नम इति पार्वती उवाच कीनोपायेन लघुना विष्णुर्नाम सहस्रकं पत्यते पण्डितेर्नित्यं श्रोतुमिच्छेत्यं प्रभु ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानन ॐ नम इति श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरानन ॐ नम इति ब्रह्मो उवाच नमोत्स्वनतय सहस्रमूर्तये सहस्रदक्षिणशिरोरुबाहवे सहस्रपुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नम इति
सञ्जय उवाच यात्र योगेश्वरो कृष्णो यत्र पत्रो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवनीतिर्मतिर्मम। श्रीभगवानुवाच अनन्यचिन्तयन्तो मम ये जनः पर्युपस्तते तेषां नित्यभयुक्तानां योगक्षेमं वहाम्यहम्। पारित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। अर्थविषिन्नस्थितिलभीतघोरेषु व्याधिषु वर्तमानं संकीर्त्य नारायणशब्दः मात्रं विमुक्तदुःखसुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्य बुद्धिरात्मा ये प्रकटे स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ नमो भगवते वासुदेवाय।